श्री गणपति अथर्वशीर्षा। हरि ओम। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि, सत्यं वच्मि, अव त्वं माम्, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानुचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्, अवदक्षिणात्तात्, अवचूर्ध्वात्तात्, अवाधरात्तात्, सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुष्यरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारस्यान्तरूपं, बिन्दरुत्तररूपं, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या। गणकऋषिः, निसृग् छन्दः, गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे, वक्रतुण्डाय धीमहि, तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं, रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं, रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं, भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्, आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमः प्रमथपतये, नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थशेषं योऽधीते स ब्रह्म भूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्न बाध्यते, स पञ्चमहापापात् प्रमुच्यते, सायमधीयानो दिवस्कृतं पापं नाशयति, प्रातर्धीयानो रात्रे कृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्राधीयानो अपिघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय देयं यो यदि मोहाद्दास्यति सपापीयान् भवति। सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत्। अनेन गणपतिभिषिञ्चति सवाग्मी भवति। चतुर्थामनस्नन् जपति स विद्यावान् भवति स यशोवान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति। यः साजसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहित्वा सूर्यवर्चस्वी भवति। सूरग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। सा सर्वविद भवति, सा सर्वविद भवति। य एवं वेद इत्युपनिषद। श्री गणेश पंचरत्न स्तोत्रम्। मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। नतेतरादिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापपद्धुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरे तरुदरं वरं वरे भवक्त्रमक्षरं कृपाकरं समाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्तरूपमन्तहीनमन्तराय कृतं नमः। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरिष्टभूतिमभ्युपैति शोचिदात्। श्री गणेशकवचम्। ईश्वर उवाच। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूर्मध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु। ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथस्य वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च हृदये विघ्नहर्ता च लिङ्गके। गजवक्त्रकटे देशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं पपठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुध्ययतामियात्। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। सरितं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचूर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुष्यरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्तरूपं बिन्दरुत्तररूपं नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकर्षिः निःसृग् गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थशेषं योऽधीते स ब्रह्म भूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्न बाध्यते, स पञ्चमहापापात् प्रमुच्यते, सायमधीयानो दिवस्कृतं पापं नाशयति, प्रातर्धीयानो रात्रे कृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्राधीयानो अपिघ्नो भवति, धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय देयं। यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत्। अनेन गणपतिभिषिञ्चति स वाग्मी भवति। चतुर्थामनश्नन् जपति स विद्यावान् भवति, स यशोवान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग् सूर्यवर्चस्वी भवति। सूरग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। सा सर्वविद भवति, सा सर्वविद भवति। य एवं वेद इत्युपनिषद श्रीगणेशपञ्चरत्नस्तोत्रम्। मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। नतेतरादिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापपद्धुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरुदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं समाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्तरूपमन्तहीनमन्तराय कृतं नमः। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण यून्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतामधूषतां सुसाहितीं सुपुत्रतां समाहितायुरिष्टभूतिमभ्युपैति शोचिरात्। श्रीगणेशकवचम्। ईश्वर उवाच। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूर्मध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः। गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा। विघ्नेशो हृदये पातु विघ्ननाथस्य वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम। विघ्नकर्ता च हृदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रकटिदेशे एकदन्तो नितम्बके। लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा। जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं पठे नित्यं गणेशस्य महेश्वरी। कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं। ग्रहपीडाज्वरारोगा ये चान्ये गुह्यकादयः। पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं। समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले। किमन्यैरसदालापैर्यत्रायुध्ययतामियात्। हरिः ॐ। नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि। त्वमेव केवलं कर्तासि। त्वमेव केवलं धर्तासि। त्वमेव केवलं हर्तासि। त्वमेव सर्वं खल्विदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं। सरितं वच्मि सत्यं वच्मि। अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचूर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तु जायते, सर्वं जगदिदं त्वत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुष्यरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारस्यान्तरूपं, बिन्दरुत्तररूपं, नादः सन्धानं, संहिता सन्धिः, सैषा गणेशविद्या गणकर्षिः। निसृग् गायत्री छन्दः, गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये, नमो गणपतये, नमः प्रमथपतये, नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थशेषं योऽधीते स ब्रह्म भूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्न बाध्यते, स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवस्कृतं पापं नाशयति, प्रातरधीयानो रात्रे कृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो अपापो भवति, सर्वत्राधीयानो अपिघ्नो भवति, धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं। यो यदि मोहाद्दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत्। अनेन गणपतिभिषिञ्चति स वाग्मी भवति। चतुर्थामनश्नन् जपति स विद्यावान् भवति, स यशोवान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति, स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग् सूर्यवर्चस्वी भवति। सूरग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते। महापापात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति। य एवं वेद इत्युपनिषद। श्री गणेश पंचरत्न स्तोत्रम्। मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभासुनाशकं नमामि तं विनायकम्। नतेतरादिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापपद्धुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरे तरुदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं समाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्तरूपमन्तहीनमन्तराय कृतं नमः। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतामधूषतां सुसाहितीं सुपुत्रतां समाहितायुरिष्टभूतिमभ्युपैति शोचिदात्। श्री गणेशकवचम्। ईश्वर उवाच। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि सम्मोदो भ्रूयुगे पातु भ्रूर्मध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये। जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथस्य वक्षसि। गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च हृदरे विघ्नहर्ता च लिङ्गके। गजवक्त्रा कटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः। व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः। हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः। य इदं पठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडा ज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी। कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च। हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुध्ययतामियात्। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। सरितं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचूर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं। त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण ऋद्धम् एतत्तौ मनुष्यरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्तरूपं बिन्दरुत्तररूपं नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकर्षिः निसृग् गायत्री छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थशेषं योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते। सायमधीयानो दिवस्कृतं पापं नाशयति। प्रातर्धियानुरात्रि कृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानु अपापो भवति। सर्वत्राधीयानु अपिघ्नो भवति। धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय देयं। यो यदि मोहाद्दास्यति सपापीयान् भवति। सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत्। अनेन गणपतिभिषिञ्चति सवाग्मी भवति। चतुर्थामनस्नन् जपति स विद्यावान् भवति स यशोवान् भवति। इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति। यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमाप्नोति। यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्ग्राहित्वा सूर्यवर्चस्वी भवति। सूरग्रहे महानद्यां प्रतिमा सन्निधौ वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। सा सर्वविद भवति, सा सर्वविद भवति। य एवं वेद इत्युपनिषद। श्रीगणेशपञ्चरत्नस्तोत्रम्। मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। नतेतरादिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्झरं नताधिकापपद्धुरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरुदरं वरं वरे भवक्त्रमक्षरम् कृपाकरं समाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तिदन्तकान्तिमन्तकान्तिकात्मजम् अचिन्तरूपमन्तहीनमन्तराय कृतं नमः। हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरिष्टभूतिमभ्युपैति शोचिरात्। श्रीगणेशकवचम्। ईश्वर उवाच। शृणु वक्ष्यामि कवचं सर्वसिद्धिकरं प्रिये। पठित्वा पाठयित्वा च मुच्यते सर्वसङ्कटात्। अज्ञात्वा कवचं देवी गणेशस्य मनुं जपेत्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। ॐ आमोदस्य शिरः पातु प्रमोदस्य शिखोपरि। सम्मोदो भ्रूयुगे पातु भ्रूर्मध्ये च गणाधिपः। गणाक्रीडो नेत्रयुग्मं नासायां गणनायकः गणक्रीडान्वितः पातु वदने सर्वसिद्धये जिह्वायां सुमुखः पातु ग्रीवायां दुर्मुखः सदा विघ्नेशो हृदये पातु विघ्ननाथस्य वक्षसि गणानां नायकः पातु बाहुयुग्मं सदा मम विघ्नकर्ता च हृदये विघ्नहर्ता च लिङ्गके गजवक्त्रकटिदेशे एकदन्तो नितम्बके लम्बोदरः सदा पातु गुह्यदेशे ममारुणः व्यालयज्ञोपवीति मां पातु पादयुगे सदा जापकः सर्वदा पातु जानुजङ्घे गणाधिपः हारिद्रः सर्वदा पातु सर्वाङ्गे गणनायकः य इदं पठे नित्यं गणेशस्य महेश्वरी कवचं सर्वसिद्धाख्यं सर्वविघ्नविनाशनं सर्वसिद्धिकरं साक्षात् सर्वपापविमोचनं सर्वसम्पत्प्रदं साक्षात् सर्वदुःखविमोक्षणं सर्वापत्तिप्रशमनं सर्वशत्रुशयङ्करं ग्रहपीडा ज्वरारोगा ये चान्ये गुह्यकादयः पठनाद्धारणाद्देव नाशमायन्ति तत्क्षणात्। धनधान्यकरं देवी कवचं सुरपूजितं समं नास्ति महेशानि त्रैलोक्ये कवचस्य च हारिद्रस्य महादेवी विघ्नराजस्य भूतले किमन्यैरसदालापैर्यत्रायुध्ययतामियात्।